ॐ गौ नमस्कार मन्त्रम् नमो गोभ्यः श्रीमतेभ्यः सौरभ्येभ्य एव च नमो ब्रह्मसुताभ्यश्च पवित्राभ्यो नमो नमः यया सर्वमिदं व्याप्तं जगत्स्थावरजङ्गमम् तामयेनु शिरसा वन्दे भूतभव्यस्य मातरम् पञ्चगावः समुत्पन्ना मध्यमाने महोदधौ तासां मध्ये तु यानन्दा तस्यै दिव्यै नमो नमः सर्वकामदुगे देवी सर्वतीर्थाभिषेचने पावने सुरभि श्रेष्ठे देवी तुभ्यं नमो नमः गौग्रासनैवेद्यमन्त्रम् सुरभिस्त्वं जगन्माता देवी विष्णुपदे स्थिता सर्वदेवमयी ग्रासम् मया दत्तमिदं ग्रसा प्रदक्षिणामन्त्रम् गां दृष्ट्वा नमस्कृत्य पूर्वाच्चैव प्रदक्षिणाम् प्रदक्षिणा कृता तेन सप्तदीपा वसुन्धरा मातरः सर्वभूतानां गावः सर्वसुखप्रदा प्रीतिमान् चाञ्चता पुंसा नित्यकार्यप्रदक्षिणा।